भगवते वासुदेवाय। ऋषिरुवाच एवं जिहासुर्नृपदेहमाजौ मृत्युं वरं विजयान्मन्यमानः शूलं प्रगृह्याभ्यपतत्सुरेन्द्रं यथा महापुरुषं कैटभोप्सु। ततो युगान्ताग्निकठोरजिह्वमाविध्यशूलं सुरेन्द्रः क्षिप्त्वा महेन्द्राजविनद्य वीरो हतोऽसि पापेति रुषा जगाद। ख आपतत्तद्विचलद्ग्रहोल्कवन्निरीक्ष्य दुष्प्रेक्ष्यमजातविक्लवः वज्रेण वज्रीशतपर्वणाच्छिनद्भुजं च तस्योरगराजभोगम्। छिन्नैकबाहुः परिघेण वृत्रः संरब्ध आसाद्य गृहीतवज्रम् हनौ तताडेन्द्रमथामरेभं वज्रं च हस्तान्यपतन्मघोनः। वृत्रस्य कर्मातिमहाद्भुतं तत्सुरासुराश्चारणसिद्धसङ्घाः अपूजयंस्तत्पुरुहूतसङ्कटं निरीक्ष्य हाहेति विचुक्रुशुर्भृशम्। इन्द्रो न वज्रं जगृहे विलज्जितश्च्युतं स्वहस्तादरिसन्निधौ पुनः। तमाह वृत्रो हर आत्तवज्रो जहि स्वशत्रुन्न विषादकालः। युयुत्सतां कुत्रचिदाततायिनाञ्जयः सदैकत्र न वै परात्मनाम्। विनैकमुत्पत्तिलयस्थितेश्वरं सर्वज्ञमाद्यं पुरुषं सनातनम्। लोकाः सपालायस्येमेश्वसन्ति विवशावशे द्विजा इव शिचाबद्धाः सकाल इह कारणम्। ओजस्सहो बलं प्राणममृतं मृत्युमेव च तमज्ञाय जनो हेतुमात्मानं मन्यते जडम्। यथा दारुमयी नारी यथा यन्त्रमयो मृगः एवं भूतानि मघवन्नीशतन्त्राणि विद्धि भोः। पुरुषप्रकृतिर्व्यक्तमात्मा भूतेन्द्रियाशयाः शक्नुवन्त्यस्य सर्गादौ न विना यदनुग्रहात्। अविद्वानेवमात्मानं मन्यते नीशमीश्वरम्। भूतैः सृजति भूतानि ग्रसते तानि तैः स्वयम्। आयुश्रीः कीर्तिरैश्वर्यमाशिषः पुरुषस्य याः भवन्त्येव हि तत्काले यथा निच्छोर्विपर्ययाः। तस्मादकीर्तियशसोर्जयापजययोरपि समस्यात् सुखदुःखाभ्यां मृत्युजीवितयोस्तथा। सत्त्वं रजस्तम इति प्रकृतेर्नात्मनो गुणाः तत्र साक्षिणमात्मानं यो वेद न स बध्यते। पश्यमान्निर्जितं शक्रवृक्नायुधभुजं मृधे घटमानं यथा शक्ति तव प्राणजिहीर्षया। प्राणग्लहोऽयं समर इष्वक्षो वाहनासनः अत्र न ज्ञायते मुष्यजयो मुष्यपराजयः। श्रीशुक उवाच इन्द्रो वृत्रवचः श्रुत्वा गतालीकमपूजयत् गृहीतवज्रः प्रहसंस्तमाह गतविस्मयः। इन्द्र उवाच अहो दानवसिद्धोऽसि यस्य ते मतिरीदृशी। भक्तः सर्वात्मनात्मानं सुहृदं जगदीश्वरं भवानतार्षीन्मायां वै वैष्णवीं जनमोहिनीं यद्विहायासुरं भावं महापुरुषताङ्गतः। खल्विदं महदाश्चर्यं यद्रजः प्रकृतेस्तव वासुदेवे भगवति सत्त्वात्मनि दृढामतिः। यस्य भक्तिर्भगवति हरौ निःश्रेयसेश्वरे
विक्रीडतोऽमृताम्भोधौ किं क्षुद्रैः खातकोदकैः। श्रीशुक उवाच इति ब्रुवाणावन्योन्यं धर्मजिज्ञासया नृप युयुधाते महावीर्याविन्द्रवृत्रौ युधाम्पते आविध्यपरिघं वृत्रः कार्ष्णाय समरिन्दमः इन्द्राय प्राहिणोद्घोरं वामहस्तेन मारिष स तु वृत्रस्य परिघं करं च करभोपमम् चिच्छेदयुगपद्देवो वज्रेण शतपर्वणा दोर्भ्यामुत्कृत्तमूलाभ्यां बभौ रक्तस्रवोऽसुरः छिन्नपक्षो यथा गोत्रः खाद्भ्रष्टो वज्रिणाहतः कृत्वाधरां हनुं भूमौ दैत्यो दिव्युत्तरां हनुं नभो गम्भीरवक्त्रेण लेलिहोल्बणजिह्वया दंष्ट्राभिः कालकल्पाभिर्ग्रसन्निव जगत्त्रयम् अतिमात्रमहाकाय आक्षिपं स्तरसागिरीन् गिरिराट्पादचारीव पद्भ्यां निर्जरयन्महीं जग्रास स समासाद्य वज्रिणं सहवाहनं महाप्राणो महावीर्यो महासर्पजिवद्विपम् वृत्रग्रस्तन्तमहालक्ष्य स प्रजापतयः सुदाः हा कष्टमिति निर्विण्णाश्चुक्रुषुः समहर्षयः निगीर्णोऽप्यसुरेन्द्रेण न ममारोदरङ्गतः महापुरुषसन्नद्धो योगमायाबलेन च भित्त्वा वज्रेण तत्कुक्षिन्निष्क्रम्य बलभिद्विभुः उच्चकर्तशिरः शत्रोर्गिरिशृङ्गमिवौजसा वज्रस्तु तत्कन्धरमाशु वेगः कृन्तन् समन्तात् परिवर्तमानः न्यपातयत्तावदहर्गणेन यो ज्योतिषामयनेवार्त्रहत्ये तदा चखे दुन्दुभजो विने दुर्गन्धर्वसिद्धाः समहर्षिसङ्घाः वार्त्रघ्नलिङ्गैस्तमभिष्टुवानामन्त्रैर्मुदा कुसुमैरभ्यवर्षन् वृत्रस्य देहान्निष्क्रान्तमात्मज्योतिररिन्दम पश्यतां सर्वलोकानामलोकं समपद्यत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे वृत्रवधो नाम 12 सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।